वाग्यज्ञेन कल्पताम्। ॐ जीवन्मुक्त लक्षणम्। जीवः शिवसमायुक्तः ज्ञानाज्ञानसमासमः एकानेकसमश्चैव जीवन्मुक्तः स उच्यते। एकं ब्रह्म जगत्सर्वम् अखण्डं भासते सदा अनादिभान्ति भूतानि जीवन्मुक्तः स उच्यते। एकधा बहुधा चैव दृश्यते जलचन्द्रवत् आत्मवत् सर्वमेकं तु जीवन्मुक्तः स उच्यते। सर्वभूतसमं ब्रह्म भेदो भेदो न विद्यते। एकमेवाधिपश्यन्ति जीवन्मुक्तः स उच्यते। कर्मा कर्म न पश्यन्ति सर्वकर्म विमोचकम् निष्कर्म कर्म कर्तारम् जीवन्मुक्तः स उच्यते। लोभमोह परित्यक्त आशापाशविवर्जितः सुखं दुःखं न जानाति जीवन्मुक्तः स उच्यते। कर्ममुक्तः क्रियामुक्तः नित्यमुक्तश्चिदात्मकः कायमाया परित्यक्तः जीवन्मुक्तः स उच्यते। दिवारात्रि न जानाति दारपुत्रादिकं समम् दयातोषौ मृदुभाष्यम् जीवन्मुक्तः स उच्यते। कामनाकार्यनिर्दोषः कार्याकार्यव्यवस्थितः स्वहितात्मनि सन्तुष्टः जीवन्मुक्तः स उच्यते। गुणदोषापरिच्छिन्नः गुणागुणपरीक्षकः गुणत्रयविहीनश्च जीवन्मुक्तः स उच्यते। सन्तुष्टसकलावस्थः सदानन्दसुखात्मकः सर्वलोकप्रियं भाष्यं जीवन्मुक्तः स उच्यते। पूर्णानन्दोऽहमस्मीति पूर्णानन्दोऽस्मि सर्वदा पूर्णात् पूर्णतरं येन जीवन्मुक्तः स उच्यते। जाग्रत्स्वप्नसुषुप्तीनां साक्षी देहचतुष्टयम् सर्वसाक्षी निरालम्बः जीवन्मुक्तः स उच्यते। एकात्मभावनादेव यदि भावं नहि नहि लोकान्तश्चैवमेकान्तः जीवन्मुक्तः स उच्यते। शान्तिवृद्धि क्षमापूर्णः शान्तिर्दान्तिर्मुहुर्मुहुः भक्तिभावं परित्यज्य जीवन्मुक्तः स उच्यते। आनन्दमखिलं सर्वम् आनन्देति चिदात्मकम् आनन्दं परमानन्दः जीवन्मुक्तः स उच्यते। तत्पदस्य तदात्मानं त्वं पदस्य चिदात्मकम् असि पदे सदा मग्नं जीवन्मुक्तः स उच्यते। निर्धूतं च निरापेक्षं जितसङ्गं जितेन्द्रियं प्रतापः पुरुषं येन जीवन्मुक्तः स उच्यते। प्रज्ञानं हृदयावर्तं विज्ञानं कृतमानसा अज्ञानं शृङ्खलाच्छेद्यं
जीवन्मुक्तः स उच्यते दृश्यादृश्यसमं चैव दृष्टादृष्टसमं तथा दर्शने बुद्धिस्थातव्यम् जीवन्मुक्तः स उच्यते अयमात्मा चिदध्यक्षम् अहमस्मीति भावना सर्वभावविहीनश्च जीवन्मुक्तः स उच्यते अहं भावं न गृह्णीयात् अहंकर्ता कदाचन अहंकारातीतमानं जीवन्मुक्तः स उच्यते जीवन्मुक्त इति व्याख्या व्याख्यानं च परं दत्तेन कथितं व्याख्या जीवन्मुक्तः स उच्यते जीवन्मुक्तः स उच्यते इति श्री दत्तात्रेय मुनि विरचितं जीवन्मुक्तलक्षणं सम्पूर्णम्। ओ